श्री सीतारामचंद्राभ्यां नमः। सुंदरकांडं श्रीमद्वाल्मीकि रामायणं सुंदरकांडं प्रथमः सर्गः। ततो रावणनीताया सीताया शत्रुकर्तना ये पद्मन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरा समुद्रग्रशिरो जीवो गवां पतिरिवा भवो अथ वैदुर्यवर्णेषु साद्बलेषु महाबल धीर सलिलकल्पेषु विचचार यथा सुखं द्विजान्विताशयन् धीमान् उर्सापादपान् अडन् मृगान् सशुभं निघ्नन् प्रवृद्धैव केसरी नीललोहितमाञ्जिष्ठा पद्मवर्णैश्चितासिते स्वभावसिद्धिर्विम्रेर्धातुभिः समलङ्कृतं कामरूपिभिराभीष्टम् अभीक्ष्णं सपरिच्छदे यक्षकिन्नर गन्धर्वैर्देवकल्पैः शपन्नगैः सतस्य गिरिवर्जस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नागैवाभवौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम् अंजलिं प्राङ्मुखं कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणां दिशं प्लवगप्रवरैर्दृष्टः प्लवने कृतनिश्चया ववृधे रामवृद्ध्यर्थं समुद्रे पर्वसु निःसृमान् शरीरासन् लीलङ्घ्येषुरर्नवम् बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं स च चालाचलश्चासु मुहूर्तं कविपीडिता तरुणां पुष्पिताग्राणां सर्वं पुष्पमसाति तेन पादपमुक्तेन पुष्पोघेन सुगन्धिना सर्वथा संवृता शैलो भवो पुष्पमयो यथा केन चोत्तं वीर्येण पीड्यमानः पर्वतः सलिलं तं सहस्राव मदमत्सैवद्भुता पीड्यमानस्तु बलिना महेन्द्रसेन पर्वतः निर्वर्तयामास काञ्चनाञ्जनराजति मुमुच च शिला शैलो विशालाः समनः शिलाः मध्यमेनातिसाजस्व धूमराजिरिवानल हरिणा पीड्यमानेन पीडमानानि सर्वता गुहाविष्टानि सर्वाणि विनेदुर्विकृतैश्वरे स महान् सत्त्वसन्नादः शैलपीडानिमित्तिजा पृथिवीं पूरयामास दिशस्योपवनानि च शिरोभे पृथिवीर्नागा व्यक्तस्वस्तिकलक्षणे भमन्तः पावकं घोरं ददं सुरदर्शनैः शिला तास्तदा सविशिर्दष्टा कुपितैस्तैर्महाशिला जज्ज्वलुपावकोद्दीप्ता विबुधुश्च सहस्रदायानि तौ सदजालानि तस्मिन् जातानि पर्वते विसग्नान्यपि नागानां न सेकुसमितुं विषं भिद्यते यं गिरिर्भूतैरिति मत्वा तपस्विना त्रस्ता विद्याधरा तस्मात् उत्पेतु स्त्रीगणैः भानुभूमिगतं हित्वा हैममाशवभाजनं पात्राणि च महार्हाणि कर्कांश हिरण्मयान् लेह्यानुच्चावचान् भक्षान् मांसानि विविधानि चार्सवानि च चर्माणि खड्गांश कनकत्सरून् कृतकण्ठगुणाक्षीवारक्तमाल्यानुलेपना रक्ताक्षा पुष्कराक्षास गगनं प्रतिपेदिरे हारनूपुरकेयूरा पारिहार्धधरा स्त्रिया विस्मिता समितास्तस्तुराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षया सहितास्तस्तुराकाशे भिक्षां सपृष्ठपर्वतं शुश्रुभुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे येषु पर्वतशङ्कासु हनुमान् मारुतात्मजा स्थितिर्कति महावेगः समुद्रं वरुणालयं रामार्थं वानरार्थं च चिकीर्षन् कर्म दुष्करम् समुद्रस्य परम्पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरावाच श्रुत्वा तेषां तपस्विनां तमप्रमेयं ददृशो पर्वते वानरर्षभं दुधुवे च सरोमानि च कम्पे चानलोपमा ननाद च महानादं सुमहानिवतो यदा आनुपूर्व्या च वृत्तं तल्लाङ्गुलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराजीवोडगं तस्य लाङ्गुलमाविद्धमतिवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमानो महोडग बाहु संस्तम्भयामास महापरिगसन्निभौ आसजाद कपिः कट्यां चरणौ चुकोच च संहृत्य च भुजौ श्रीमान् सतैव च शिरोधरां तेजः सत्त्वं तथा वीर्यमाविवेश स वीर्यवान् मार्गमालोकयन् दूरा दुर्धप्रणिहिते क्षण रोधहृदये प्राणान् आकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरा निकुच्य कर्णो हनुमान् उत्पतिष्यन् महाबल वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः सरस्वसन विक्रमा गच्छेत् तद्वद् गमिष्यामि लङ्कां रावणपालितां नहि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैः वेगेन गमिष्यामि सुरालयं यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः गद्वा राक्षसराजानां आनयिष्यामि रावणं सर्वथा कृतकार्योऽहं यस्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरोत्तमा उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं हीने स कपिकुञ्जरः समुत्पतति वेगात् तु वेगात्ते नगरोहिना संहृत्य विटपान् सर्वान् समुत्पेतु समन्ततः स मत्तको यष्टवकान् पादपान् पुष्पशालिनः उद्भान्नुर्वेगेन जगाम विमलेम्बरे ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धोमिव बान्धवा तमुरुवेगोन्मथिता शालासान्ये निर्नगोत्तमा अनुजग्मुर्हनुमन्तं शन्यायिव महीपतिं सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपि हनुमान् पर्वताकार बहुबाद्भुतदर्शनः सारवन्तोथजे वृक्षा न्यमज्जलनवनां भसि भयादि महेन्द्रस्य पर्वतावरुणालये स नानाकुस्मैकीर्णः कपिः साङ्कुडकोडकैः सुशुभे मेघसङ्कासः कद्योतैरिव पर्वतः विमुक्ता तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाभ्यवसीय
प्रपीयन्त सलिले निवृत्तासु हृदो यथा ढगुत्वेनोपपन्नं तद्विचित्रं सागरे पतद्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ स महार्णवः पुष्पोगेण सुगन्धेन नानावर्णेन वानर बभौ मेघैवोद्यन वै विद्युद्गणविभूषिता तस्य वेगसमुद्भूते पुष्पस्तुयमदृश्यत ताराभिर्विरामाभिरुदिताभिरिवाम्बरं तस्याम्बरगतो बाहु ददृशा ते प्रसारितो पर्वताग्राद् विनिष्क्रान्तो पञ्चास्याविपन्नगोऽपि वह्निव बभौ चापि सोर्मिजालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकवि तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणा नैने विप्रकाशेते पर्वतस्थाविवानलो पिङ्गे पिङ्गाक्षमुख्यस्य व्यति परिमण्डले चक्षुषी सम्प्रकाशित चन्द्रसूर्यायुवस्थितौ मुखं नासिकया तस्य ताम्रया तम्रमा बभो सञ्जया समभिस्पृष्टं यथा स्यात् सूर्यमण्डलम् लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वजिवोच्छ्रितं लाङ्गूलचक्रो हनुमान् शुक्लदंशो नीलात्मज व्यरोचत् महाप्राज्ञ परिवेशीव भास्करस्ते देशेनातिताम्रेण राजस महाकवि महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तर्गतो वायुर्जीमूतिव गर्जति खे यथा निपतत्युल्का उत्तरान्ताद्विनिश्रिता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्कासो व्यायतः सुशुभे कपि प्रवृद्धैव मातंग कक्षया बध्यमानया उपरिष्टात् शरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासी तदा कपि जम जम देशं समुद्रस्य जगाम स महाकपि स तु तस्याङ्गवेगेन सोनमादिविलक्ष्यते सागरस्योर्मिजालानां मूर्धा शैलवर्त्मनाम् अभिन्नंस्तु महावेग पुपूरे स महाकवि कविवातस्य बलवान् वेगवातस्य निर्गत सागरं भीमनिर्ह्रादं कम्पयामास तुर्भृशं विकर्षन् मूर्मिजालानि विहन्ति लवनां दत्ति कुप्लुवे कपिशार्दूलो विकरन्निविरोधति भेरुनन्दर संकाशा निर्गतांसो महार्णवे अत्यक्रामन् महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्घोष्टं जलं प्रजलदं तदा अम्बरस्थं विबभ्राजे शरदभ्रमिवाततं तिमिनप्रजसाकुर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्तनेनैव शरीराणि शरीरिणां क्रममानं समीक्षात विदुगा सागरं लवा व्योमनीतं कपिशार्दूलं सुपर्णमिव नीरे 10 योजन विस्तीर्णा 30 योजनमायता छायावानरसिंहस्य जवे चारुतरा भवत्वेताव्रघनराजीव वायुपुत्राणुगामिनी तस्य सुरे छाया पतिता लवरां भति सुरे स महातेजा महाकायो महाकपि वायुमार्गे निरालम्बे पक्षवाणी पर्वत येनासो याति बलवान् वेगेन कपिकुञ्जरा तेन मार्गेण सहसा द्रोणीचत्वविवारणवः आपाते पक्षिसंहारां पक्षिराजिवभ्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुराजनवर्णानि नीलमञ्जष्टकानि च कपिना कृत्यमानानि महाभ्राणि चकासिरे प्रविशन्नभ्रजालानि निष्पतंस पुनः पुनः प्रच्छन्नस्य प्रकाशस्य चन्द्रमा इव दृश्यते प्लवमानं तु तं दृष्ट्वा प्लवगं परितं तदा बभ्रशुस्तत्र पुष्पाणि देवगन्धर्वचारणा तथा पुनहितं सूर्या प्लवन्तं वानडेश्वरं शिसेवे च तदा वायुरामकार्यार्थसिद्धये ऋष्यस्तपुष्पैनं प्लवमानं विहायसा जगुस्तदेवगन्धर्वा ततं सन्तो वनौ तं नागा चतुष्टवो यक्षारक्षांसु विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लवम् तस्मिन् प्लवगसार्दूले प्लवमाने हनुमति स्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनुमता करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुना तेन सगरेण विवर्धिता इक्ष्वाकुकपिवश्चायं तन्नार्हस्य साधितुं तथा मया विधातव्यं विश्रमेत् यथा कपि शेषं च मयि विश्रान्तः सुखीकोऽपि करिष्यति इति कृत्वा मतिं साधुं समुद्रस्तन्नमं वसि हिरण्यनाभं मयि नाकं भुवाति गिरिशत्तमम् स्वाम्यासुरसङ्घानां देवराज्ञा महात्मना पातालनिलयानां हि परिदर्शन्निवेशिता त्वमेषां ज्ञातवीर्याणां पुनरेवोत्पत्तिष्यतां पातालस्याप्तमेयस्य द्वारमावृत्य तिष्ठति तीर्थगोर्धमधस्यैव शक्तिश्चे शैलवर्धितुं तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिशत्तमः स एष्पतिशार्दूलस्त्वां पर्येति विर्धवान् हनुमाननाम कार्यार्थी भीमकर्मा क्षमाप्लुतः अस्य साह्यं मया कार्यामिक्ष्वाकुकुलवर्तिना मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरुसाचिव्यमस्माकं नः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं तथां मन्यमुदीरयेत् शैलादुर्गमुत्तिष्ठ तिष्ठत्वेषु कपिस्त्वयि अस्माकमतिथिस्यैव पूज्यस्तप्लवताम्बरा चामीकर्मः नाव देवगन्धर्वसेवितः हनुमान् तयि विश्रान्तः सुताशेषं गमिष्यति काकुत्स्थस्यानुशंस्यं च मैथिल्यास विवासनं श्रमं च प्लवगेन्द्रस्य समीक्षस्थातुमर्हसि गिरण्यगर्भो मैनाको निशम्यलवनाम्बश उत्पपातजलात् पूर्णं महाद्रुमलतावृतः स सागरजलं भित्त्वा बहुवात्युच्छ्रितस्तदा
यथा जलधरं भित्त्वादित्यरश्मिर्दिवाकर स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गानि सागरेण नियोजिता सात् कुम्भमयी शृङ्गे सकिन्नरमहोरगे आदित्योदय शङ्काशैरुल्लिखद्भिरिवाम्बरं तस्य जाम्बुनदे शृङ्गे पर्वतस्य समुत्थिते आकाशं सत्सङ्काशं भगवत्काञ्चनप्रभं जातरूपमयी शृङ्गैर्भ्राजमानैर्महाप्रभैः आदित्यसत्सङ्काशः शोभवद्गिरिशत्तमः समुत्थितमशङ्गेन हनुमानग्रतः स्थितं मध्यलवनतुल्यस्य विघ्नो यमिति निश्चितः स तमुच्यतमत्यर्थं महावेगो महाकपिः वर्षापातयामास जीमूतमेव मारुतः स तदा सादितस्तेन कपिना पर्वतोत्तमा बुद्ध्वादशहरिर्वेगं जार्स च ननाद च तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिं दमानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमा निपत्यमं शृङ्गेषु सुखं विश्रम्य गम्यतां राघवस्य कुले जाते हृदि परिवर्धितः स्वत्वं रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यं येषु धर्मः सनातनः स्वयं तत्प्रतिकारार्थी पत्ता सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदिता योजनानां शतं चापि कपिरेशमाप्लुता तव सानुसुविश्रान्तस्य सम्प्रक्रमतामिति तिष्ठत्वमहिषार्दूलमयि विश्रम्य गम्यतां तदिदं गन्धवत् स्वादु कन्दमूलफलं बहु तदा स्वाद्य हरिश्रेष्ठ विश्रान्तोत गमिष्यसि अस्माकमपि सम्बन्धः कविमुख्यतयास्तु वै प्रख्यातस्तेषु लोकेषु महागुणपरिग्रह वेगवन्ता प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिथे किल पूजारः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्जादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मना पुत्रस्तस्य विवेकेन सदृशः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् तं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे तात पर्वतः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडायुगवेगिना ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिवे भूतानि च वयं जग्मुस्तेषां पतन शङ्कया ततः क्रुद्धः सहस्राक्ष पर्वतानां शतक्रतो पक्षां शिक्षेद वज्रेण ततः शतसहस्रशः स मामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः स्वस्नेन महात्मना अस्मिन् लवन्तो ये च पक्षुप्ता प्लवगोत्तमा गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्योऽसि मम मारुते त्वया ममैष्यं मन्दः मुख्यमहागुणः अस्मिन् एवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनः कर्तुं त्वमर्हसि महामते श्रमं मोक्षाय पूजां च ज्ञानहरिषत्तमा प्रीतिं च मम सामान्यस्य प्रीतोऽस्मि तव दर्शनात् एव मुक्तः कपिश्रेष्ठस्तं नवोत्तमम् अब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरे सोपनीयतां त्वरते कार्यकालो मे हस्याप्यति वर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा यत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवा जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वत समुद्राभ्यां बहुमानादवीक्षिता पूजितश्चोपन्नाभिराशिर्भिरभिनन्दिता अथोर्ध्वं दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेम्बरे भूयस्त्वद्भं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जर तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं प्रसतंसो सुराः सर्वे सिद्धाश्च परमर्शया देवताश्चाभवन् हृष्टास्तत्रस्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षस्य वासवा उवाच वचनं धीमान् परितोषात् सगद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव सचिपति हिरण्यनाभ शैलेन्द्र परितुष्टोऽस्मि ते वृषम् अभयं ते प्रयच्छामि गच्छामि यथा शुभं सायं कृतं तेषु महद्विश्रान्तस्य हनुमता क्रमतो योजनशतं निर्भयस्य भये सति रामस्य विहिता एव याति दासरथे कपि सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं दया स्वतत्प्रहर्षमलवत् विपुलं भर्वतोत्तमा देवतानां गतिं दृष्ट्वा परितुष्टं गतक्रदं स वै दत्तवरः शैलो बहुवावस्थितस्तदा हनुमान् स मुहूर्तेन व्यतिचक्रां सागरं ततो देव्याः सगन्धर्वा सिद्धा सपरमर्शय अब्रुवन् सूर्यसङ्काशं सुरसां नागमात्रम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वं मूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं धर्षाक्रालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजयस्यत्युपायेन विषादं वा गमिष्यति एवं मुक्त्वा तु सा देवी देवतैरभिषत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं बहु विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनुमन्तम् आवृत्येदमुवाच मम भक्ष्य प्रतिष्ठस्त्वम् ईश्वरेण वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविषेदं माननं वरेश पुरा दत्तो मया धात्रेति सत्वरा व्यादाय वक्त्रं विप्लं स्थिता सा मारुते पुराय मुक्तः सुरसया प्रहृष्टवदनो ब्रवीत् रामोदासहतिर्नामा प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चाभिभार्यया अन्यकार्यविषक्तस्य वधवैरस्य राक्षसे सीता हिता भारदा रावणेन यशस्विनी तस्या सकाशं दूतं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य सायं विषयवासनि अथवा मैत्रीं दृष्ट्वा रामं चाकृष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रति शृणोमि ते एवं मुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कसीदेश्वरो मम न प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना सा नागमाता हनुमतः निवेश्य वदनं वेद्य गन्तव्यं मानडोत्तम वरेश पुरा दत्तो मम धात्रेति सत्परा व्यादाय विपुलं वक्त्रं स्थिता सा मारुते पुरा
एवं मुक्तः सुरसया क्रुद्धो वानरपुङ्गव अब्रवीत् कुरु वै वक्त्रं येन मां विसहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायतं दशयोजनविस्तारो हनुमान् अभवत् तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाप्यास्यं विंशतियोजनमायतं हनुमानस्तु ततः क्रुद्धस्त्रिंशद्योजनमायतः चकार सुरसा वक्त्रं चत्वारिंशत् तथोच्छ्रितं बभूव हनुमान् वीरः पञ्चाशद्योजनोच्छ्रितः चकार सुरसा वक्त्रं षष्टिं योजनमुच्छ्रितं तदैव हनुमान् वीरः सप्ततिं योजनोच्छ्रितः चकार सुरसा वक्त्रं अशीतिं योजनोच्छ्रितं हनुमानन्दप्रक्षो नवतिं योजनोच्छ्रितः चकार सुरसा वक्त्रं शतयोजनमायतं तद्दृष्ट्वा व्यादितं त्वास्यं वायुपुत्रः स बुद्धिमान् दीर्घजिह्वं सुरसया सुभीमं नरकोपमं स संक्षिप्त्यात्मनः कायं जिमूतिव मारुति तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपद्यात् तद्वक्त्रं निष्पत्य च महाबल अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणी नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यसासीत् वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छौम्य यथा सुखं समानाय च वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्मसदुष्करं साधु साध्वीति भूतानि प्रशंसुस्तदा हरिं ससागरमनादृश्य मभ्यत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमा सेविते वारिधाराभिः पदगैः स निसेविते चरिते केचिकाचार्ये ऐरावत् निसेविते सिंहकुञ्जर शार्दूला पद्मोरगवाहने विमाने सम्पदद्भिश्च विमले समलङ्कृते भद्रासनि समस्पर्श्वै पावकैर्विशोभिते कृतपुण्यैर्महाभागे स्वर्गजिद्भिरधिष्ठिते वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्व नाग यक्ष समाकुले विविक्ते विमले विश्वे विश्वावसुनि सेविते देवराज गजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशा सेविते वीरैर्विद्याधर गणैर्भिते जगां वायुमार्गे च गरुत्मानिव मारुति हनुमान् मेघजालानि प्राकर्षन् मारुतो यथा काला गुरु सवर्णानि रक्तपीतसितानि च कपिना कृष्णवानानि महाभ्राणि चकाशिरे प्रविशन् व्रजालानि निष्पतं स पुनः पुनः प्राविशेन्दुरिवा भाति निष्पतं प्रविशन् सदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजा भेजं वरं निरालम्बं पक्षियुक्तिवा दृढात् प्लवमानं तु तं दृष्ट्वा सिंहिकानां राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अत्यदीर्घस्य कालस्य भविष्याम्यहमाश्रिता इदं मम महासत्त्वं चिरस्य वशमागतम् इति संचिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमानायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृत्पराक्रमः प्रतिलोमेन वातेन महानौरिवसागरे तेजगोर्धमधस्यैव वीक्षमाणस्तदा कपि तदर्श महासत्त्वमुत्थितं लवनाम्बसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननां कपिराज्ञा यथाख्यातं सत्त्वमद्भुतदर्शनं छायाग्राही महावीर्यं तदिदं नात्र संशय सतं बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपि व्यवर्धत् महाकाय प्रावृषीव बलाहक तस्य सा कायमुद्वीक्ष्य वर्धमानं महाकपे वक्त्रं प्रसारयामास पातालं वर्षन्निवं घनराजीव गर्जन्ति वानरं समभिद्रव सदसतस्तस्या विकृतं सुमहान्मुखं कायमात्रं च मेधावी मर्माणि च महाकपे स तस्या विकृते वक्त्रे वज्रसंहरणः कपि संक्षिप्य मुहुरात्मानं निपपात महाकपि आसीस्तस्या निमज्जन्तं ददशो सिद्धचारणा द्रक्ष्यमाणं यथा चन्द्रं पूर्णं पर्वनिराहुना ततस्तस्या नखैश्चित्ते मर्मान् विकृत्य वानरः उत्पातात् वेगेन मनः सम्पादविक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपाति स कपिप्रवीरो वेगेन बब्धिदे पुनरात्मवान् हृतहृत्ता हनुमता पपात विदुराम्बति स्वयंभुवैव हनुमान् तस्या निपातने तां हतां वानरेणासु पतितां वित्तसिंहिकां भूतान्याकाश्चारिणी तमूचुक्लवगोत्तमं भीममध्यसितं कर्म महत्सत्त्वं तया हतं साधयार्थमभिप्रेतमरिष्टं प्लवताम्बर जस्तेतानि चत्वारि वानरेन्द्र यथा तव धटिर्दष्टिर्मतिर्दाक्षं स कर्मसि न सीदति स तैस्तं पूजितः पूज्या प्रतिपन्नप्रयोजने जगामाकाशमादिश्य पन्नगाशणवत्कपि प्राप्तभूयस्तपारस्तु सर्वतः परिलोकयन् योजनानां तपस्यान्ते वनराजिं ददर्श च पतन्नेव विभद्रं भूषितं द्वीपं शाखा मृगश्रेष्ठो मलयोपवनानि च सागरं सागरानुपजान् ध्रुवान् सागरस्य च पत्नीनां मुखान्यपि विलोकयत् स महामेघशङ्कासं समीक्षात्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारमतिमान्मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसा मयि कौतूहलं कुर्जुरिति मेने महामति ततः शरीरं संक्षिप्य तन्मयि दर्शन्निवं पुनः प्रकृतिमापेदे भीतमोहैवात्मवान् तद्रूपमति संक्षिप्य हनुमान् प्रकृतो स्थितः त्रीणक्रमाणि विक्रम्य बलिवीर्यहरो हरि सचारु नानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरसख्यं प्रतिपन्नरूप समीक्षितात्मा समवेक्षितार्थ ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्जमूर्ध्ने कपिस्तु तस्मिन् निपपातपर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य
विलोक्य तीरे च महोदधिस्तदा ददर्श लंका ममरावती विवाह। इत्यार्थ श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे प्रथमां श्री सीतारामार्पणमस्तु। ओम श्री सीतारामचंद्रार्पणमस्तु। करचरण कृतं वा